पातञ्जलानि योगसूत्राणि समाधिपादः अथ योगानुशासनम् योगः चित्तवृत्तिनिरोधः तदा द्रष्टुः स्वरूपे अवस्थानं वृत्तिसारूप्यम् इतरत्र वृत्तयः पञ्चतयः क्लिष्टाः प्रमाण विपर्यय विकल्प निद्रा स्मृतयः प्रत्यक्ष अनुमान आगमाः प्रमाणानि विपर्ययो मिथ्याज्ञानम् अतद्रूप प्रतिष्ठम् शब्दज्ञानानुपाती वस्तुशून्यो विकल्पः अभाव प्रत्ययालम्बना वृत्तिर्निद्रा अनुभूत विषय असंप्रमोषः स्मृतिः अभ्यासवैराग्याभ्याम् तन्निरोधः तत्र स्थितौ यत्नोऽभ्यासः स तु दीर्घकाल नैरन्तर्य सत्कारासेवितो दृढभूमिः दृष्टानुश्रविक विषयवितृष्णस्य वशीकारसंज्ञा वैराग्यम् तत्परं पुरुषख्यातेर् गुणवैतृष्ण्यम् वितर्क विचार आनंद अस्मिता रूपानुगमात् संप्रज्ञातः विराम प्रत्यय अभ्यासपूर्वः संस्कारशेषो अन्यः भवप्रत्ययो विदेह प्रकृतिलयानां श्रद्धा वीर्य स्मृति समाधि प्रज्ञापूर्वक
इतरेषाम् इतरेषाम् तीव्रसंवेगानां तीव्रसंवेगानाम् आसन्नः आसन्नः मृदु मृदु मध्य मध्य अधिमात्रत्वात् अधिमात्रत्वात् ततोऽपि विशेषः ततोऽपि विशेषः ईश्वरप्रणिधानाद्वा ईश्वरप्रणिधानाद्वा क्लेशकर्म क्लेशकर्म विपाकाशयैर् अपरामृष्टः अपरामृष्टः पुरुषविशेष ईश्वरः तत्र निरतिशयं सर्वज्ञबीजं स एष पूर्वेषामपि गुरुः कालेनानवच्छेदात् तस्य वाचकः प्रणवः तज्जपस्तदर्थभावनम् ततः प्रत्यक्चेतन अधिगमोऽपि अन्तरायाभावश्च व्याधि स्त्यान संशय प्रमाद आलस्य अविरति भ्रान्तिदर्शन अलब्धभूमिकत्व अनवस्थितत्वानि चित्तविक्षेपाः ते अन्तरायाः दुःख दौर्मनस्य अङ्गमेजयत्व श्वासप्रश्वासा विक्षेपसः भुवः तत्प्रतिषेधार्थम् एकतत्वाभ्यासः मैत्री करुणा मुदिता उपेक्षाणां सुख दुःख पुण्य अपुण्य विषयाणां भावनातः चित्तप्रसादनम् प्रच्छर्दन विधारणाभ्यां वा प्राणस्य विषयवती वा प्रवृत्तिरुत्पन्ना मनसः स्थितिनिबन्धिनी विशोका वा ज्योतिष्मती वीतरागविषयं वा चित्तं स्वप्ननिद्रा ज्ञानालम्बनं वा यथाभिमत ध्यानाद्वा परमाणु परममहत्त्वान्तो